चतुर्जातोत्पवस्य रैत्रीनाम्याः अस्य कुमात्याः कुशमेन चतुर्जातोत्पवस्य आद्यानाम्याः द्विधुमात्याः अष्टेषां चतुर्जातोत्पवस्य अमेयानाम्याः सह कुम्भायां सबन्धवद्धायां सवात्वद्धायां क्षेमस्थैः विजयभीत्य अभयारोग्यदाष्टैश्वर्यां तथं धर्मार्थकामोक्ष चतुर्विधापरमुष्यसहसं मनोमानसिद्ध्यर्थं सीतारामलक्ष्मणप्रसन्नाञ्जने स्वं देवतामुखस्य सीतारामलक्ष्मणप्रसन्नाञ्जने स्वं देवताप्रीत्यर्थं यावच्चतुर्दशाङ्गेन ध्यानवाहनादिषोडशोपचारः पूजां च करिष्ये भक्तकुन्दमः प्रायः सूर्यकोटिसौक्तवान् निर्विघ्नं कुरु मे देव सर्वकार्यसर्वमहानं देवता आत्मसंस्कारां लोक्यामि दशसंस्कार विष्णुहे सीतावल्लभाय धीमहे तन्नो श्रीरामचन्द्रः प्रचोदयातुः सीतारामलक्ष्मणप्रसन्नाञ्जने स्वं देवता पुण्यामः ध्यायामि ध्यानं लोक्यामि आवाजामि लोक्यामि पादाभ्योपाख्यं लोकयामि हस्तयोगो अर्थं लोचयामि मुखे आज्ञं लोचयामि दष्टभयामि स्नानं होमा भविष्यामयो स्नानं यदातः मा जनचित्तयोमात्रा तस्य वाचेजमात्रः तस्मान्मुखाजिन्दः भावोजनैताजनः चित्तोदयनाष्टभयामि श्रीसीतारामलक्ष्मणः प्रसन्नाञ्जने स्वं देवतापुण्येवः इति चित्तोदकस्थानं समर्पयामेः चित्तोदकस्थानं समर्पयामेः तदन्तत्वेन पञ्चामृतस्नानं च करिष्ये पञ्चामृतस्नानं च करिष्ये ओमाख्याय सोमो गायत्रे शिलाभिषेके